प्रतिग्रामसमुद्भूतं द्वारकामयि वासिनं भक्ताभीष्टप्रदं देवं सायिनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमोघ्नरतं सायिनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं सायिनाथं नमामि तम्। साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायिनाथं नमामि तम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम्। धनधान्यान् दरिद्र्यानः समदृष्टेन पश्यति करुणासागरं देवं सायिनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्ता नवतीर्थार्धदासतौ अञ्चिञ्च महिमानन्तं सायिनाथं नमामि तम्। अञ्चिञ्च महिमानन्तं सायिनाथं नमामि तम्। प्रतिग्रामसमुद्भूतं द्वारकामयि वासिनं भक्ताभीष्टप्रदं देवं सायिनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमोघ्नरतं सायिनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं सायिनाथं नमामि तम्। साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायिनाथं नमामि तम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम्। धनधान्यान् दरिद्र्यानः समदृष्टेन पश्यति करुणासागरं देवं सायिनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्ता नवतीर्थार्धदासतौ। अंचिञ्च महिमानन्तं सायिनाथं नमामि तम्। अंचिञ्च महिमानन्तं सायिनाथं नमामि तम्। प्रतिग्रामसमुद्भूतं द्वारकामयि वासिनं भक्ताभीष्टप्रदं देवं सायिनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमोघ्नरतं सायिनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं सायिनाथं नमामि तम्। साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायिनाथं नमामि तम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम्। धनधान्यान् दरिद्र्यानः समदृष्टेन पश्यति करुणासागरं देवं सायिनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्ता नवतीर्थार्धदासतौ अंचिञ्च महिमानन्तं सायिनाथं नमामि तम्। अंचिञ्च महिमानन्तं सायिनाथं नमामि तम्। प्रतिग्रामसमुद्भूतं द्वारकामयि वासिनं भक्ताभीष्टप्रदं देवं सायिनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमोघ्नरतं सायिनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं सायिनाथं नमामि तम्। साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायिनाथं नमामि तम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम्। धनधान्यान् दरिद्र्यानः समदृष्टेन पश्यति करुणासागरं देवं सायिनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्ता नवतीर्थार्धदासतौ अञ्चिन्त्य महिमानन्तं सायिनाथं नमामि तम्। अञ्चिन्त्य महिमानन्तं सायिनाथं नमामि तम्।